शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्यद्विरदवक्त्राद्य पारिषद्या परस्यतं विघ्नं निघन्ति सततं विक्षक्ष्वेनं तमाश्रये। व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषं पराशरात्मजं वन्दे शुकतातं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमोन्नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे। यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। ॐ नमो विष्णवे प्रभविष्णवे। श्रीवैशंपायन उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठरः शान्तनवं पुनरेवाभ्याभाषत। युधिष्ठर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कमर्चनः प्राप्नुयुः मानवाः शुभम्। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुः जन्म संसारबन्धनात्। श्रीभीष्म उवाच जगत्प्रभुं देवदेवं अनन्तं पुरुषोत्तमं तुवन्नाम सहस्रेण पुरुषः सततोत्थितः तमेवच्छारयन्नित्यं भक्त्या पुरुषमव्ययम्। ध्यायन् स्तुवन्नमस्त्यं च याजमान्यः तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरम्। लोकाध्यक्षं सुवन्नित्यं सर्वदुःखादिगो भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनम्। लोकनाथं महाद्भूतं सर्वभूतभवोद्भवम्। येष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चेन्नरः सदा। परमं यो महातेजः परमं यो महत्तपः परमं यो महद्ब्रह्मा परमं यः परायणम्। पवित्राणां पवित्रं यो मङ्गलानं च मङ्गलम् दैवतं देवतानं च भूतानां यो व्ययः पिता। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिं च प्रलयं यान्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। विष्णोर्नाम सहस्रस्य वेदव्यासो महामुनिः छन्दोऽनुष्टुप् तथा देवो भगवान् देवकीसुतः। अमृतांशूद्भवो बीजं शक्तिर्देवकीनन्दनः त्रिशामाहृदयं तस्य शान्तर्घ्ये विनियुज्यते। विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम्। अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्ट्यप्चन्दः। श्रीमहाविष्णुपरमात्मश्रीमन्नारायणो देवता अमृतांशूद्भवो भानुरिति बीजं देवकीनन्दनस्पृष्टेति शक्तिः। उद्भवः शोभनो देव इति परमो मन्त्रः शङ्खभृन्नन्दकीचक्रीतिकीलकम्
चारंगधन्वा गधाधर इत्यस्त्रम् रथांगपाणिरक्षोभ्य इति नेत्रम् त्रिसामा सामगस्सामेति कवचम् आनंदम् परब्रह्मेति योनिः ऋतुसुदर्शनकाल इति दिग्बन्धः श्री विश्वरूप इति ध्यानम् श्री महाविष्णु प्रीत्यर्थे सहस्रनाम स्तोत्र जपे विनियोगः ध्यानम् क्षीरोदन्मत्प्रदेशे शुचिमणि विलसत् सैकते मौक्तिकानां मालाक्लुप्तासनस्तः स्फटिकमणिनिभैः मौक्तिकैः मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैवुपरि विरचितैः मुक्तिपीयूषवर्षैः आनन्दीः नः पुनीयात् अरिनळिनगदा शङ्खपाणिः मुकुन्दः भूपादौ यस्य नाभिः वियदसुरनिलः चन्द्रसूर्यौ च नेत्रे कन्नावा शास्त्रिरोज्यौ मुखमपि दहनो यस्य वासोऽयमब्धिः अन्तस्थं यस्य विश्वं सुरनरकगगो भोगि गन्धर्वदैत्यैः चित्रं रं रम्यते तं त्रिभुवन वपुषं विष्णुमीशं नमामि ॐ नमो भगवते वासुदेवाय शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकांतं कमलनयनं योगिहृद्यानगम्यं वंदे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्सांगं कौस्तुभोद्भासितांगं पुण्योपेतं पुंडरीकायताक्षं विष्णुं वंदे सर्वलोकैकनाथं नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे ॐ नमो विष्णवे प्रभविष्णवे ससङ्कचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणम् सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदश्यामं मायताक्षं अलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये ॐ विश्वं विष्णुर्वशत्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञो क्षरयेव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशर्वशिवस्ताणुः भूतादिर्निधिरव्ययः संभवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभूशंभुरादित्यः पुष्कराक्षो महास्वनः अनाधिनिधनो दाता विधाता दातुरुत्तमः अप्रमेयो हृषीकेशः पद्मनाभोमरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्थविष्टः स्थविरो ध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रतर्धनः प्रभूतस्त्रिककुब्धामा पवित्रं मङ्गलं परम् ईशान्यः प्राणदः प्राणो ज्येष्ठः श्रेष्ठप्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरधर्षः कृतज्ञः कृतिरात्मवान् सुरेशशरणं शर्मा विश्वरेता प्रजाभवः अहः संवत्सरो व्याळः प्रत्ययः सर्वदर्शनः
अजस्सर्वे सर्वसिद्धः सिद्धिसर्वादिरच्युतः वृषा कपिरमेयात्मा सर्वयोगविनिस्पृतः वसुर्वसुमना सत्यः समात्मा सम्मितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुः विश्वयोनिशुचिस्रवाः सर्वगः सर्वविद्वानुः विश्वक्सेनो जनार्दनः वेदो वेदविदव्यंगो वेदांगो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहा चतुर्द्रंशश्चतुर्भुजः ब्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रासुः अमोघः शुचिरूर्जितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वैद्यो वैद्यः सदा योगी वीराः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् आमेयात्मा महाधृधृत् महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनोहंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपा पद्मनाभः प्रजापतिः अमृच्युस्पर्श दृक्सिंह संतता संधिमान् स्थिरः अजो दुर्मर्षण शास्त्र विश्रुतात्मा सुरारिह गुरुर्गुरुतमो धामा सच्च सच्च पराक्रमः निमिषो निमिषस्रग्वी वाचस्पतिरुधारधीः अग्रणीर्ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् अवर्तनो निवृतात्मा संवृत सम्प्रमर्धनः अह संवर्तको वह्निः अनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वसृग्विश्वभुग्विभुः सत्कर्ता सत्कृतः साधुः जघ्नुर्नारायणोन्नरः असंख्ययो प्रिमेयात्मा विशिष्टश्चिष्टकृच्छुचिः सिद्धार्थसिद्धसंकल्पा सिद्धिदत्सिद्धिसाधनः वृषा हि वृषभो विष्णुः वृषपर्वा वृषोधरः वर्धनो वर्धमानश्च विवक्तश्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुतो वसुः नैकरूपो बृहद्रूपः शिपिविष्टः प्रकाशनः ओजस्तेजो द्युतिधरः प्रकाशात्मा प्रतापनः बुद्धसृष्टाक्षरो मन्त्रः चन्द्रांशुर्भास्करद्युतिः अमृतांशूद्भवो भानुः शिशुबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नादः पवनः पावनो नलः कामः कामकृत्कान्तः कामकामप्रदप्रभुः युगादिकृद्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो वसिष्ठशिष्टेष्ट शिखण्डी नहशो वृषः क्रोधो क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रदितः प्राणः प्राणदो वासवानुजः अम्पानिधिरधिष्ठानाम् अप्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुः आदिदेवः पुनर्धरः अशोकस्तारणस्तारः सूरः सौरिर्जनेश्वरः अनुकूलः शतावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत्
महद्बुद्धो वृद्धात्मा महाक्षो गरुड़ध्वजः अतुलशरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिज्ञयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सहः महीधरो महाभागो वेगवानमिताशनः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परतिः परमसृष्टः तुष्टः पुष्टः सुभेक्षणः रामो विरामो विरजो मार्गे नेयो नयानयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठपुरुषप्राणप्राणदप्रणवप्रदुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुसुदर्शनकालः परमेष्टिपरिग्रह उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्ताणुप्रमाणं बीजमव्ययम् अर्धोनर्धो महाकोशो महाभोगो महाधनः अनिर्विण्णस्तविष्टो भूधर्मयोपो महामकः नक्षत्रनेमि नक्षत्रीक्षमक्षामः समीहनः यज्ञयज्ञो महाजश्च कर्तृसत्रं सताङ्गतिः सर्वदर्शी निवृतात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुभोषः सुखदः सुहृत् मनोहरोजितक्रोधो वीरबाहुर्विदारणः स्वापनः स्ववशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भोधनेश्वरः धर्मगुद्धर्मकृद्धर्मी सत्सत्क्षरमक्षरम् अविज्ञातसहस्रांशु विधातकृतलक्षणः गभस्तिनेमि सत्त्वस्थः सिंहाभूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपोमृतपः सोमपुरिजित्पुरुषत्तमः विनयो जय सत्यसन्दो दाशार्हः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भो निधिरनान्तात्मा महोदधिशयोऽन्तकः अजो महार्ह स्वाभाव्यो जिता मित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षः महाशृङ्गकृतानकृत् महावराहो गोविन्द सुशेषणकनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेधस्वाङ्गोजितकृष्णो दृढः सङ्घर्षणोच्युतः वरणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्य सहिष्णुर्गतिसत्तमः सुधन्वाकण्णपरशुदारुणो द्रविणः प्रदः दिविस्पृक्सर्वदृक्वासो वाचस्पतिरयो निजः त्रिसामासामगः सामा निर्वाणं भेषजं भिषक्
सन्यासकृच्छमशान्तो निष्ठा शान्तिपरायणः शुभांगशान्तिदस्रष्टा कुमुदः कुवलेशयः गोहितो गोपितर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृतात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीनिवासा श्रीपतिश्रीमताम्बरः श्रीदश्रीश श्रीनिवास श्रीनिधिश्रीविभावनः श्रीधर श्रीकर श्रेया श्रीमान् लोकत्रयाश्रयः स्वच्छस्वंग शतानंदो नंदिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्चिन्न संशयः उदीर्ण सर्वतश्चक्षु अनीश शाश्वत स्थिरः भूषयो भूषणो भूति विशोक शोकनाशनः अर्चिष्मानर्चित कुम्भो विशुद्धात्मा विशोधनः अनिरुधो प्रीतिरदः प्रद्युम्नो मितविक्रमः कालनेमिनिहावीरः सौरिशूरः सूरजनीश्वरः त्रिलोकात्मा त्रिलोकेश केशव केशः हरिः कामदेवः कामपालः कामी कान्तकृतागमः अनिर्देश्य वपुर्विष्णु वीरो नन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद्ब्रह्माणि ब्रह्म ब्रह्मज्ञ ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रं स्तुतस्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गति सत्कृति सत्ता सद्भूति सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतावासो वासुदेवः सुरासुनिलयो नलः दर्पः दर्पदो दृप्तो दुर्धरो धापराजितः विश्वमूर्तिर्महामूर्ति दीप्तिमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिशताननः एको नैकः सवक किं यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषमसूनो घृथाशीरचलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृत् सुमेधामेतजो धन्यः सत्यमेधाधराधरः तेजो वृषो द्युतिधरः सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् समावर्तो निवृतात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावापो दुरारिह शुभाङ्गो लोकसारङ्गः सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजशनिःशृङ्गी जयन्तः सर्वविद्यैः सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाह्रदो महागर्तो महाभूतो महानिधिः कुमुदकुन्दरकुन्दपर्जन्यः पावनो निलः
अमृताशो मृतवपुः सर्वज्ञ सर्वतो मुखः सुलभः सुव्रत सिद्धः शत्रुजिच्चित्रुतापनः न्यग्रोधो दुम्बरोऽश्वत्थश्चाणूरान्धनिगाधनः सहस्रार्चि सप्तजिह्व सप्तैधा सप्तवाहनः अमूर्तिरनघोचिन्त्यो भयकृद्भयनाशनः अणुर्बृहत्कृशस्तूलो गुणभृन्निर्गुणो महान् अधृतस्प्रदृतस्वास्थप्राङ्वशो वंशवर्धनः भारभृत्कथितो योगी योगीशः सर्वकामदः आश्रमश्रमणः कामा सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्यवान् सात्विक सत्यः सत्यधर्मपरायणः अभिप्रायप्रियारोह प्रियकृत् प्रीतिवर्धनः विहाय सगतिर्ज्योति सुरुचिर्हुतभुग्विभुः रविर्विरोचनः सूर्यः सविता रविलोचनः अनन्तो हुतभुग्भोक्ता सुखदो नैकदोऽग्रजः अनिर्विण्णः सदामर्षी लोकादिष्टानमद्भुतः सनात्पनातनतमः कपिलः कपिरव्ययः स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्तिभुक् स्वस्तिदक्षिणः अरौद्रः कुण्डलीचक्री विक्रमूर्जितशासनः शब्दातिगशब्दसः शिशिरः शर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणः क्षिमिणाम्बरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तरणो दुष्कृतिः पुण्यो दुःस्वप्रनाशनः वीराहारक्षणस्तन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीजितमन्युर्भयापः चतुरश्रोघवीरात्मा विदिशो व्याधिशो दिशः अनाधिर्भूर्भुवो लक्ष्मी सुवरो रुचिराङ्गदः जननो जनजन्मादि भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासः प्रजागरः ऊर्ध्वगसत्पदाचारः प्राणदः प्रणवप्रणः प्रमाणम् प्राणनिलयः प्राणधृत्प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्ममृत्युजरातिगः भूर्भुवस्वस्तुरस्तारः सविता प्रपितामहाः यज्ञो यज्ञपतिर्यज्ञा यज्ञाङ्गो यज्ञवाहनः यज्ञभृत्यज्ञकृत्यज्ञी यज्ञभुक्यज्ञसाधनः यज्ञान्तकृत्यज्ञगुह्यम् अन्नमन्नादयेव च आत्मयोनिस्वयं जातो वैखानः सामगायनः देवकीनन्दनस्रष्टा क्षितीशः पापनाशनः शङ्खभृत्नन्दकीचक्री सारङ्गधन्वगदाधरः रथाङ्गपाणिरक्षोभ्यो सर्वप्रहरणायुधः सर्वप्रहरणायुध ॐ नमः इति वनमाली गदीशाङ्गी शङ्की चक्री च नन्दकी श्रीमन्नारायणो विष्णुः वासुदेवोऽभिरक्षतु वनमाली गदीशाङ्गी शङ्की चक्री च नन्दकी श्रीमन्नारायणो विष्णुः वासुदेवोऽभिरक्षतु वनमाली गदीशाङ्गी शङ्खी चक्री च नन्दकी श्रीमन्नारायणो विष्णुः वासुदेवोऽभिरक्षतु इतीदं कीर्तिनीयस्य केशवस्य महात्मनः नामं सहस्रदिव्यानाम् अशेषेण प्रकीर्तितम् य इदं शृणयात् नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयत् किञ्चित् सोमुत्रेह च मानवः वेदाङ्गो ब्राह्मणः साक्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धः स्यात् शूद्रः सुखमवाप्नुयात् धर्मार्दीपाप्नुयाद्धर्मम् अर्धार्दी चार्दमाप्नुयात्
कामना वाप्नुयात् कामी प्रजार्थी चाप्नुयात् प्रजाः भक्तिमान्यः सदुत्थाय शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यश प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् न भयं क्वचिद्वाप्नोति वीर्यं तेजश्च विन्दति भवत्य रोगो द्युतिमान् बलरूपगुणान्वितः रोगार्तो मुच्यते रोगात् बद्धो मुच्यते बन्धनात् भयान्मुच्येत भीतस्तु मुच्येतापन्न आपदः दुर्गण्यातितिरत्यासु पुरुषः पुरुषोत्तमम् स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्मसनातनम् न वासुदेवभक्तानाम् अशुभं विद्यते क्वचित् जन्ममृत्युजराव्याधिभयं नैवोपजायते इमं स्तवमधीयानः श्रद्धा भक्तिसमन्वितः युज्येतात्मा सुकाङ्क्षान्ति श्रीधुति स्मृतिकीर्तिभिः न क्रोधो न च माच्छर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे यौ सच्चन्द्रार्कनक्षत्रं खं दिशो भूर्महो दधिः वासुदेवस्य वीर्येण विधृतानि महात्मनः ससुरासुरगन्धर्वं सयक्षोरगराक्षसं जगद्वेष वर्ततेदः कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजोबलं धृतिः वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानामाचारः प्रथमं परिकल्पितः आचारः प्रभवो धर्मो धर्मस्य प्रभुरच्युतः ऋषयः पितरो देवाः महाभूतानि दातवः जङ्गमाजङ्गमं चेदं जगन्नारायणोद्भवम् योगो ज्ञानं तदा साङ्ख्या विद्या शिल्पादिकर्म च वेदशास्त्राणि विज्ञानं एतत् सर्वं जनार्दनात् एको विष्णुर्महाद्भूतं पृथ्वीभूतान्यनेकशः त्रील्लोकान् व्यापभूतात्मा भुङ्गे विश्वभुगव्ययः इमं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितम् पटेद्य इच्छते पुरुषः श्रेयः प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभुमव्ययम् भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवं न ते यान्ति पराभवं ॐ नम इति अर्जुन उवाच पद्मपत्रविशालाक्ष पद्मनाभसुरोत्तमा भक्तानामनुरक्तानां त्राता भवजनार्दन श्रीभगवानुवाच यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन स्तुत एव न संशयः स्तुत एव न संशयं ॐ नम इति व्यास उवाच वासनात्वासुदेवस्य वासितं ते जगत्त्रयं सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते श्रीवासुदेव नमोऽस्तु ते ॐ नम इति पार्वत्युवाच केनोपायेन लघना विष्णोर्नाम सहस्रकं पठ्यते पण्डितैर्नित्यं श्रोतुमिच्छाम्यहं प्रभो ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे
सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम नाम वरानन ॐ नमः इति ब्रह्मोवाच नमोस्तनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः सहस्रकोटियुगधारिणे ॐ नमः इति संजयोवाच यत्र योगीश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिः ध्रुवा नीतिः मतिर्मम श्रीभगवानुवाच अनन्ताश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय संभवामि युगे युगे आर्ता विचिन्नाः शिथिलाश्च भीताः घोरेषु च व्याधिषु वर्तमानाः संकीर्त्य नारायण शब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति यदक्षरपदभ्रष्टं मात्रहीनं तु यद्भवेत् तत्सर्वं क्षमत्वां देव नारायण नमोस्तुते कायेन वाचा मनसेन्द्रियैर्वा बुद्धात्मना वा प्रकृतैस्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि।